कलशोपरि चक्रमुद्राङ्कदर्शयेत् गोविन्द प्राक्कलशेषु प्राक्चतुर्कलशेषु ऋग्वेदपुरुषमावाहयामि ॐ अग्निवीले पुरोहितं यज्ञस्यादेव विद्विजौ देवतारम्यत्तधातामम् दक्षिणे अथर्ववेदपुरुषाय नमः अथर्ववेदपुरुषमावाहयामि चतुर्कलशेषु ओमेश्वराय नमस्तदेवो वत्सुया प्रार्थयविश्वेश्वराय नमः आप्यायत्नमग्निया देवतागमोत्तरे तजस्वरे प्रजापते सामवेदपुरुषाय नमः ओमाप्याय स्वसमेरुते विश्वदस्वभूष्य स्वरावाजस्य भङ्गते उत्तरे अथर्ववेदपुरुषाय नमः ॐ संज्ञादेवे विष्टाय आपो भवन्तु वेदमेः संज्ञानविश्रावन्तुनः मध्यकलशे श्री सीतालक्ष्मणवत्सरेण श्रीरामचन्द्रमावाहयामि ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात् आग्नेयवर्षे द्विकलशेषु चण्डाय नमः प्रचण्डाय नमः विद्यावाक्याभ्यर्च्या वायव्यकलशे ॐ जयाय नमः भद्राय नमः सुभद्राय नमः ॐ ऐशान्ये ॐ जयाय नमः विजयाय नमः ॐ आग्नेयदिग्भागे ॐ धात्रे नमः विधात्रे नमः अभ्यर्चयेत् पुष्पं समर्पयामि ओमायने देवरायणे दुर्गानन्द पुष्पिणेः रुद्राष्ट्रपुण्डरीकानि समुद्रस्य गृहायुवे दिव्यश्रीपर्वतचन्दनं समर्पयामि हरिद्राजोर्गं समर्पयामि गन्धं पशुः कुङ्कुमं समर्पयन्ति कुङ्कुमादिपर्वतद्रव्याणि समर्पयामि पुष्पैः पूजयामि ॐ नारायणाय नमः अनुకుంటూ పుష్పాలు పూజిస్తూ ఉండండి ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः हरये नमः श्रीकृष्णाय नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि इदं धूपमाघ्रापयामि धूपाన్ని తీసుకుని చూపించండి దీపాన్ని పక్కన ఉంచండి దీపాలుగా నమస్కారం చేసుకోండి అక్కడి నుంచి అఖండ దీపారాలు प्रत्यक्ष रूपं सुन्दरे भजामि वन्दे कृष्णजातवेदो दक्षिणरे कुम्मदा पशोदुश्चमक्षमाणः देवनं सदिशोदश रूपदीपानन्दनं शुद्धाचमनीयं समर्पयामि नैवेद्यं समर्पयामि यदादायः नारिकेलफलं निवेदयामि अमृतफलानि काश्मीरफलं चोदफलं निवेदयामि తొక్కుని ఆ కొబ్బరికాయ కొట్టేసి తీసుకురండి అంటే కలసం పెట్టుకోవటం